अन्तरिक्षछन्दो ज्योत्स्छन्दः समाश्छन्दो नक्षत्राणि छन्दो वाक्छन्दो मनश्छन्दः कृकिछन्दो हिरण्यछन्दो गोश्छन्दो जाछन्दो स्वछन्दः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा अम्बे अम्बिके अम्बालिके नमानयति कश्चन सहस्य स्वकः सुभद्रिका काङ्कीलवासिनीम् ॐ गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो मम अहं जानि गर्भधमा त्वं जासि गर्भधम्मा गायत्री तिष्ठभजगत्यनुष्ठपङ्क्त्या सह बृहत्स्नेहगुग्वशुचिभिः संयन्तत्वा सह स्तोमः सहस्रन्दः आवृतः सह प्रमादिकया सुप्तदेव्याः पूर्वे खां पन्थामनुदश्यतिरान्वालेभिरे रथ्यो नरस्मिन्नः जज्जाग्रतो दूरमुदेति देवन्तः सुप्तुष्यतथेवेति धूरङ्गमञ्ज्योतिकां ज्योतिरेकान्तन्मे मनः शिवसङ्कल्पमस्तु ॐ